अस्तु। ॐ श्रौत्रार्हन्ति जनैर्मुम्यैर्महर्षिभिर्हरिदिवं तोष्टूयमानोऽप्यगुणो बिभर्विजयते तराम् पूर्वार्धे कथितास्तुतिपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकृदृभ्यो नमऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। तर्हि इदानीम् उदात्तयणो हल्पूर्वात् इति सूत्रं वयं पश्यामः। हम्म, एषा तत्र पुटसङ्ख्या अस्ति 519 नवदशोत्तरपञ्चदश पञ्चशत। हम्म, आ, हम्म। शत्रुनुमो नद्यजाति किं कथयति इति चेत् शत्रुरनुमा न न एतत्तु पठितं खलु इतः पठनि उदात्तयणो हल्पूर्वात् इति। हम्म, उदात्तयणो हल्पूर्वात् उदात्तयणः इति पञ्चमी विभक्तेः एकवचनान्तं भवति समस्तपदमिदं। हल्पूर्वात् एतदपि पञ्चमी विभक्तेः एकवचनान्तं भवति। तर्हि विग्रहः कथमिति चेत् उदात्तश्च एषः यण च अथवा उदात्तश्चासौ यण च उदात्तयण् तस्मात् उदात्तयणः एवं विग्रहः बहुव्रीहेः भवति। न न हा उदात्तश्चासौ यण उदात्तयण् कर्मधारय क्षन्तव्य कर्मधारय उदात्तयण हल्पूर्वात् इत्यत्र बहुव्रीहिः अस्ति हल्पूर्वं यस्य सः हल्पूर्वः तस्मात् हल्पूर्वात् इति बहुव्रीहिः। शत्रुर्नो नद्यजादित्यतः नद्यजादित्यनुवर्तते अञ्चेश्छन्दस्य सर्वनामस्थानमित्यतः सर्वनामस्थानमित्यनुवर्तते कर्षात् ततो मह्यं तुदात्त इत्यतः उदात्तः सावेकाचस्तृतीयादिर्विभक्तिः इत्यतः विभक्तिः इति च अनुवर्तते। ततः सूत्रार्थः अत्र द्रष्टव्यः। उदात्तस्थाने यः यण् नाम कश्चन स्वरः उदात्तसंज्ञकः तस्य स्थाने आगतः यः यण् सः च यण् हल्पूर्वः भवेत्। तस्मात् पूर्वं कश्चन यण् भवेत् तादृश यणः तस्मात् परा या नदी यथा गते पाठे अस्माभिः पठितं नाम तस्मात् परतः नदीसंज्ञकः वर्णः अथवा शसादिर्विभक्तिः या अस्ति सा उदात्ता भवति इति सूत्रस्य अर्थः। अत्रोदाहरणं द्रष्टव्यं वेदमन्त्रांशः चोदयित्री सूनृतानाम् इति एकम् उदाहरणम्। अत्र चोदयित्री इत्यत्र अस्ति विचारः। तत्र च्युतप्रेरणे इति धातोः णिच् इति प्रत्ययः भवति। तत्र प्रेरणार्थकः णिच्। ततः पुगन्तलघुपदगुणेन चोदि इति धातुः सिद्धः भवति। ततः कर्तृर्थेण तृच इत्यनेन त्रिच् प्रत्ययः भवति चोदि तृ इडागमः आर्धधातुकस्य इडबलादेः चोदि इ तृ। ततः एचोयवायावः इत्यनेन धातोः गुणः इकारस्य एव् इति गुणः चोदे इ तृ। ततः एचोयवायावः इत्यनेन अयादेशः चोदयितृ इति जायते। ततः चोदयितृ इति ऋकारान्तः अस्ति इति कारणतः स्त्रीत्वविवक्षायां ऋण्नेभ्यो ङीप् इत्यनेन ङीप् इति प्रत्ययः भवति तस्य इ इति अवशिष्यते। ततः चोदयितृ इ इति स्थिते चोदयितृ इत्यत्र यः ऋकारः अस्ति तस्य ऋकारस्य रेफादेशः जायते। तदनन्तरं चोदयित् ऋ इ चोदयित्री इति शब्दः सिद्धः भवति। अत्र वयं पश्यामः चोदयित् र इ इति स्थिते हा त्रिच् यः अस्ति सः चित् प्रत्ययः अस्ति तत्र चकारस्य इति संज्ञा अस्ति। अतः कारणात् चितः इति सूत्रेण तस्य उदात्तता अन्तोदात्तता अपि भवति। नाम
तृ इत्यत्र विद्यमानः यः ऋ सः ऋकारः उदात्तः भवति। तस्य स्थाने एव एषः चोदीत्री इत्यत्र विद्यमानः रेफः आगतः अस्ति, यः यण् अस्ति, उदात्त यण् अस्ति एषः, उदात्तस्य स्थाने आगतः यण्, उदात्त यण् अस्ति एषः। अतः अ, तस्मात् यणः पूर्वं हल् अपि अस्ति, हल् पूर्वः इत्युक्तं खलु, चोदयित् ऋ इ रेफात् पूर्वं यणकः हल् कः अस्ति, त अस्ति। अतः एतादृश उदात्त स्थानस्य उदात्तस्थानात् ऋ इति यणः परतः तत्र नदीसंज्ञकः वर्णः अस्ति ई। सः अत्र उदात्तः भवति केन, उदात्त यणो हल्पूर्वात् इत्यनेन, पश्चात् अनुदात्तं पदमेकवर्जम् इत्यनेन अन्ये सर्वेपि अनुदात्ताः भवन्ति इति भावः। इति एकम् उदाहरणं स्पष्टम्। आं महोदय, स्पष्टमस्ति। समीचीनम्। द्वितीयमस्ति नेत्री, नेत्री इति। अत्रापि तथैव विचाराः सन्ति। णीयप्रापण इति धातोः त्रिच् प्रत्ययः भवति, अन्यः सर्वोऽपि विचारः चोदयित्री इति वदेव अस्ति। अत्रापि यण उदात्तस्थानः अस्ति यण् रेफः, तत् सः उदात्तः कथं, चितः इति सूत्रेण, यतः त्रिच् इति चित् अस्ति, अत एव त्रिचि चकारानुबन्धस्य प्रयोजनं भवति उदात्त अन्तोदात्तविधानाय। तत धातोः गुणः भवति नी स्थाने ए इति भवति, ने तृ पुनः ङीप् नेत्री इति भवति। अतः ई यः अस्ति अत्र नदीसंज्ञकः, तस्य उदात्तयणो हलपूर्वात् इत्यनेन उदात्तता भवति, ततः अनुदात्तं पदमेकवर्जम् इत्यनेन शेषनिघातः भवति इति। नेत्री इति उदाहरणं चोदयित्री इति उदाहरणवदेव अस्ति। एतत्तु हलपूर्वः यः उदात्तयण्, तस्मात् परा या नदी सा उदात्ता भवति इत्येतस्य वाक्यांशस्य उदाहरणम्। इदानीं तादृश उदात्त अनुमानं नास्ति, तत्र स्क्रीन् अपि तत्र न दृश्यते वा? अधुना तत्र किञ्चित् दृश्यते। हा। अधुना मम सविधे तु नेट्वर्क् सम्यक् एव अस्ति इति अनुमिनोमि अहं, यतोहि तत्र फैबर् इण्टर्नेट् यदस्ति लेण्ड्लैन् अपि तत्, तत्र कनेक्टेड् एव अस्ति तत्। हा अधुना अपि कनेक्टेड् एव अस्ति, न जानामि किम् इति। तत्र हा, स्क्रीन् अपि ब्लाङ्क् जातं कम्प्लीट्लि, तत् ब्लाक् ओहो अभवत्, अतः ओहो, एव भवति। तर्हि एतद् नेत्री इति उदाहरणं तु स्पष्टं खलु। तद् तत्रैव तत्र ब्लाक् अभवत् महोदय। तर्हि पुनः वदामि, एषा नेत्री इति पुनः वदामि। हा हा। तर्हि णीय इति धातोः त्रिच् प्रत्ययः, नाम यथा चोदयित्री इत्यत्र विचारः कृतः खलु, तथैव सर्वः अपि विचारः नेत्री इत्यत्रापि अत्र अस्ति। तर्हि प्रकृते नी धातोः त्रिच् प्रत्ययः, त्रिच् अस्ति चित्, अतः चितः इत्यनेन अन्तोदात्तता भवति। नेत् धातोः गुणः भवति नेतृ, ङीप् ङीप् एतस्य इ अवशिष्यते, नेतृ इ इति स्थिते। ततः नेतृ इत्यत्र विद्यमानः यः ऋकारः अस्ति, तस्य ऋवर्णस्य स्थाने तत्र यण् भवति, इको यण् च इत्यनेन सः उदात्तयण् अस्ति, नाम उदात्तस्य ऋकारस्य स्थाने आगतः यण् अस्ति। अतः अस्मात् परतः विद्यमानः यः ईकारः सः उदात्तयणो हलपूर्वात् इत्यनेन सूत्रेण तत्र उदात्तः भवति, ततः शेषनिघातेन अन्तोदात्तता च अत्र भवति इति भावः, इति विचारः नेत्री। अवगतं महोदय। अवगतं खलु? हा आम्, अवगतं महोदय। हा। तर्हि एतदुदाहरणद्वयं चोदयित्री नेत्री, एतदुदाहरणद्वयम् उदात्तस्थाने यः यः यण् हल्पूर्वः, तस्मात् परा या नदी सा उदात्ता भवति इति एतस्य वाक्यांशस्य उदाहरणद्वयमिदम्। इदानीम् द्वितीयः वाक्यांशः कः, नाम अनुदात्तस्थाने यः यण् हल्पूर्वः, तस्मात् परा शसादिर्विभक्तिः उदात्ता भवति, तस्य उदाहरणम् अग्रिमे वाक्ये अस्ति, ऋतं देवाय कृण्वते सवित्रे इति। तर्हि प्रकृते कृण्वते इति उदाहरणं नैव, सवित्रे इति उदाहरणं भवति। सम्यक्। तर्हि सवितृ शब्दः अस्ति अत्र ऋकारान्तः, ततः ङे प्रत्ययः भवति, ङे इत्यस्य ए अवशिष्यते।
इको एणचि इत्यनेन ऋकारस्य यण् भवति रेफः, तर्हि सवितृ, सवितृ ए इति जायते। ततः प्रकृते उदात्तयणोः पूर्वात् इत्यनेन सूत्रेण अ, ए इति यः अस्ति सः उदात्तः सम्पद्यते। अतः ततः शेषनिघातः भवति अनुदात्तं पदमेकवर्जम् इत्यनेन अन्यः स्वरः अनुदात्तः अत्र जायते इति अस्ति। तत्र उदात्तादनुदात्तस्य स्वरितः इत्यनेन सकारोत्तरवर्ती अकारः स्वरितः जायते, अतः इतः पूर्वं विद्यमानः ते इत्यत्र एकारः यः अस्ति सः अपि स्वरितः उदात्तः अस्ति। अतः कारणात् मुख्यविचारः तु सवित्रे इत्यत्र उदात्तविधानम् अस्ति इति अस्ति विशेषः। स्पष्टम्? स्पष्टम्। हा, सम्यक्। श्रूयते ननु मम हा, हा, ध्वनिः? अधुना अधुना श्रूयते श्रूयते। तत् किं नाम तत्र किञ्चित् दूरेण वदामि चेत् न श्रूयते इति मन्ये। अतः तत्र तथा स्यात् वा? नाम बहु पार्श्वम् आगत्य अद्य वक्तव्यं भवति। ओहो, तथा वा? तथा स्यात्, न ज्ञायते, न अद्य ज्ञायते। यतः न सामान्यतः नाम उपविश्य अहं वदामि हा, चेत् न श्रूयमाणमस्ति भवता। तत्र एवं स्क्रीन् मुखं स्थाप्य वदामि चेदेव श्रूयते अस्तु इति। अस्तु। तत्र यदि भवत्या मम शब्दः अपि मध्ये विच्छिन्नः स्यात् तर्हि अनुक्षणं वदतु, न श्रूयते इति परिज्ञानं भवति, यथा न श्रुतम् इति। भवतु, पश्यामि। इदानीं फलकं स्क्रीन् अपि दृश्यमानमस्ति खलु? आं महोदय दृश्यमानमस्ति। सम्यक् सम्यक्। अग्रिमं सूत्रमस्ति अ, ह्रस्वनुड्भ्यां मतुपु इति। अस्य विषये पश्यामः इदानीं ह्रस्वनुड्भ्यां मतुप् इति किं कथयति? तत्र ह्रस्वनुड्भ्याम् इति पञ्चमी विभक्तेः द्विवचनान्तं भवति। ह्रस्वश्च नुट् च, ह्रस्वनुडौ ताभ्यां ह्रस्वनुड्भ्याम् इति। ततः मतुप् इति प्रथमान्तं भवति। ततः प्रकृते अ, किं भवति इति चेत् अन्याः अनुवृत्तयः नाम उदात्तः अनुवर्तते, अन्तोदात्तात् इत्यादिकं च सर्वम् अनुवर्तते। सूत्रस्य अर्थः अवलोकनीयः। ह्रस्वान्तात् अन्तोदात्तात् नाम कश्चन शब्दः अपेक्षितः, सः ह्रस्वान्तः अपेक्षितः, अपि च अन्तोदात्तोऽपि अपेक्षितः। अन्तोदात्तात् अपि च नुटः, नुटश्च परः। ह्रस्वान्तात् अन्तोदात्तात् नाम ह्रस्वान्तं यदन्तोदात् अन्तोदात्तं तस्मात् परः, अपि च यः नुट् अस्ति तस्माच्च परतः यः मतुप्, हम्म, मतुबुदात्तः, सः मतुप् उदात्तः भवति इति सूत्रस्य अर्थः भवति। तर्हि अत्र वयम् आदौ ह्रस्वान्तात् अन्तोदात्तात् परतः तत्र मतुपः यः अच् अस्ति सः उदात्तः भवति इत्येतस्य उदाहरणं पश्यामः आदौ। तत्र अस्ति एतदुदाहरणं, यो अब्धिमान् उदनिमान् इयर्थि इति वेदमन्त्रांशः एषः वर्तते। सम्यक्। तर्हि अत्र विचारः अस्ति अब्धिमान् उद उदनिमान् इत्यत्र उभयत्र विचारः अस्ति। तर्हि अत्र अब्धिमान् न अस्ति, तत्र नकारस्य अनुस्वार अनुनासिकादिग्धानम् अत्र जातं वर्तते वेदे। अत्र पश्यन्तु, अब्धिमान् इति अस्ति वस्तुतः। तर्हि प्रकृते अप् इति उपपदपूर्वकात् दा धातोः अप् अप् एवं रीत्या पकारान्तः अप् शब्दः जलवाचकः भवति खलु नित्यबहुवचनान्तः, तस्मात् दा धातुः विधीयते। दा धातोः तत्र कि प्रत्ययः भवति। कर्मण्यधिकरणे कर्मण्यधिकरणे च अनेन सूत्रेण कि प्रत्ययः भवति। कि इति प्रत्ययस्य तत्र इ इति अवशिष्यते। तर्हि अप् दा इ इति जायते। अप् दा इ इति स्थिते आतुरोपीठि च इत्यनेन दा इत्यत्र विद्यमानः आकारः लुप्यते। अप् दि जष्ट्वेन पकारस्य बकारः अब्दि इति जायते। ततः मतुप् प्रत्ययः अत्र विधीयते। मतुपः मत् केवलम् अवशिष्यते, अब्दिमत्। सम्यक्।
अस्य अब्दिमान् अब्दिमन्तौ अब्दिमन्तः इत्येवं रूपाणि भवन्ति। यथा बुद्धिमान् इत्येतस्य बुद्धिमत् इति शब्दस्य यथा रूपाणि भवन्ति। तर्हि अत्र किं भवति? हा, प्रकृते एवमेव उदनिमान् इत्यपि भवति। स्वरव्यवस्था पश्चात् उच्यते उदनिमान् उदनि इति अव्युत्पन्नं वैदिकं प्रातिपदिकम् अस्ति उदनि। ततः मतुप् इति कृत्वा उदनिमत् इति भवति। प्रथमविभक्तेः एकवचने पुल्लिङ्गे उदनिमान् इति भवति। प्रयोगद्वये अपि अब्दिमान् उदनिमान् इति प्रयोगद्वये अपि मतुप् यः प्रत्ययः अस्ति सः ह्रस्वान्तात् विहितः अस्ति। ह्रस्वनुडिभ्यां मतुप् इत्यत्र किमुक्तं? ह्रस्वान्तात् अन्तोदात्तात्। ह्रस्वान्तात् उक्तम् अस्ति, किञ्च अन्तोदात्ततापि अस्ति। सम्यक्। तत्र फिषोऽन्त उदात्तः इत्यनेन सम्यक्। अतः अत्र किं भवति? ह्रस्वनुडिभ्यां मतुप् इत्यनेन मतुप् मतुप् अत्र इदानीं केन रूपेण श्रूयमाणः अस्ति? मान् इति रूपेण श्रूयमाणः अस्ति। मान् तत्र विभक्तिकार्ये कृते दीर्घः भवति खलु। अतः मतुपः मकारोत्तरवर्ती यः आकारः अस्ति सः उदात्तः भवति। ततः शेषनिघातः भवति। अनुदात्तं पदमेकवर्जम् इत्यनेन तत्र अनुदात्तादिविधानं भवति, अन्या व्यवस्था च तत्र प्रवर्तते। अपि च हा, यो इत्यत्र यः ओकारः अस्ति सः तु उदात्तः अस्ति। यथा उदात्तादनुदात्तस्य स्वरित इत्यनेन अग्रे अब्दि इत्यस्य इति स्वरितः सम्पद्यते। अपि च प्रकृते हा, यः नकारः अस्ति मान मान अब्दिमान् उदनिमान् तत्र नकारस्य आतोठिनित्यम् इत्यनेन अनुनासिकः भवति। सः तदपि एकं सूत्रम् अस्ति। परन्तु मुख्यः विचारः तु अत्र मकारोत्तरवर्ती यः आकारः नाम मतुपः यः आकारः अस्ति तस्य उदात्तता विधीयते ह्रस्वनुडिभ्यां मतुप् इत्यनेन सूत्रेण इत्यस्ति विषयः। इदं स्पष्टं वा? आं महोदय, अवगतम्। सम्यक्। ततः हम्म, अग्रे वयं पश्यामः अधुना नुटः नाम नुटः उदाहरणम् अधुना प्रस्तूयते इति एषः कथयति। अक्षण्वन्तः कर्णवन्तः सखायः इति अस्ति। अत्र अक्षण्वन्तः इत्यत्र अस्ति विचारः। अक्षण्वन्तः तर्हि अक्षि इति शब्दः अस्ति, तस्मात् शब्दात् प्रकृते मतुप् प्रत्ययः विधीयते। तर्हि अक्षि मतुपः मत् अवशिष्य अक्षि मत् इति स्थिते छन्दस्य विदृश्यते इति सप्तमाध्यायस्य एकं सूत्रं। तेन सूत्रेण हम्म, तत्र अनजादिप्रत्यये नाम मत्तु प्रत्यये परतः अक्षिमत् इति स्थिते अनङ् इति आदेशः भवति अक्षिषु। अक्षि इति शब्दस्य तत्र अस्ति खलु अस्ति तदि सत्यक्षणामनुदात्तः। आं महोदय। तस्मिन्नेव सन्दर्भे छन्दस्य विदृश्यते इत्यपि सूत्रम् अस्ति। अतः तत्र छन्दसि अपि तेन अजादिप्रत्यये परतः अनङ् उच्यते। परन्तु छन्दसि कदाचित् अजादिप्रत्ययः परतः नास्ति चेदपि अनङ् इति आदेशः भवत्येव। अतः प्रकृते अक्षिशब्दस्य प्रकृते अपि अनङ् इति आदेशः भवति। अतः तत्र अक्षि इकारस्य अनङ् अनङः अन् अवशिष्यते अक्षन् मत् इति स्थितिः जायते। अक्षन् मत् इति स्थिते ततः हा, अक्षन् इति अन्नन्तं सम्पन्नम् अधुना अनङादेशं कृत्वा ततः एकं सूत्रमस्ति अनो नुट्। अनेन सूत्रेण अन् एतस्मात् परतः मतुपः नुडागमः भवति। तर्हि का स्थितिः जायते? अक्षन् अक्षन् मत्
नाम मतुपः नुड् जातः खलु। अनङः न च अस्ति पूर्वम्। अक्षन् न मत् न द्वयमस्ति। ततः अ, प्रथम नाम नकारस्य न लोपः प्रातिपदिकान्तस्य इत्यनेन लोपः भवति। तर्हि अक्षन्मत् अक्षन् इत्यत्र अनङः यः नकारः तस्य लोपः भवति। अक्षन् मत् इदानीम् एकः एव नकारः अवशिष्यते। ततः माधुबुधः इत्यनेन वकारादेशः भवति। अक्षन् वत् ततः णत्वं भवति। षकारः अस्ति इति कारणात् नकारस्य णकारः भवति। अक्षण्वत् इति प्रातिपदिकं सिद्धं भवति। अक्षण्वान् अक्षण्वन्तौ अक्षण्वन्तः इति रूपाणि अत्र भवन्ति। तर्हि अत्र किं भवति, अस्माकं सूत्रस्य किं कार्यमस्ति, ह्रस्वनुड्भ्यां मतुपित्यनेन अत्र यः ण इति दृश्यमानः अस्ति खलु, एषः नुट् अस्ति। अतः नुटः परतः यः अस्ति मतुप्, वकारः अत्र मतुप् अस्ति। मतुपः मतुबेव अस्ति, नाम तत् मकारस्य स्थाने वकारः जातः अस्ति इति कारणात् एषः अत्र वकारः उदात्तः भवति। ततः उदात्तत्वे सति शेषनिघातादिकं भवति। अथ अक्षण्वन्तः इत्यत्र स्वरव्यवस्था उच्यते। तर्हि कथं सूक्ष्मतया स्वराः तत्र गृहीताः सन्ति सूत्रकारेण इति ज्ञायते। तर्हि किम् एतदुदाहरणं स्पष्टं वा आं भवत्यै? महोदय एतत् स्पष्टमस्ति। समीचीनम्। अक्षण्वन्तः कर्णवन्तः सखा इति जातम्। इदानीम् अत्र दलकृत्यानि सन्ति। नाम अन्तोदात्तात् किम् इति अस्ति। तत्र निमित्तद्वयमुक्तं खलु। नाम अन्तोदात्तात् एतत् किमर्थम् उच्यते। तदेव तत्र प्रत्युदाह्रियते। मा त्वा विददि विददिषुमान् इति। मा त्वा विददिषुमान् इति। तर्हि अस्मिन् प्रत्युदाहरणे हा अन्तोदात्तात् इत्येतस्य अनुवृत्त्या यद् लभ्यते तस्य प्रयोजनम् अत्र अस्माभिः अवगन्तव्यं वर्तते। नाम अन्तोदात्तात् परतः मतुप् भवेत्। यदि अन्तोदात्तः नास्ति सः शब्दः, तादृशात् परतः मतुप् अस्ति, तर्हि अत्र स्वरव्यवस्था अपेक्षिता न प्रवर्तते इति भावः। तर्हि प्रकृते इषुमान् विददि विदद् इषुमान् विदद् इषुमान् इषुमान् इति शब्दः अस्ति। अत्र यः मतुप् अस्ति सः मतुप् यः अस्ति तस्य प्रकृते, सः मतुप् प्रकृते उदात्तात् परतः नास्ति, अन्तोदात्तात् परतः नास्ति। ह्रस्वात् तु परतः अस्ति। इषु इत्यत्र ह्रस्वः अस्ति, तस्मात् तु परतः अस्ति। परन्तु इषु इत्यत्र विद्यमानः उकारः उदात्तः नास्ति। कथं नास्ति चेत् तदर्थम् इषु शब्दस्य रूपसिद्धिः किञ्चित् चिन्तनीया भवति अत्र। तत्र औणादिकम् एकं सूत्रमस्ति। धान्ये नित् धान्ये नित् इति अधिकारे एकं सूत्रमस्ति, इषेः किच्च। तेन तत्र ईषधातोः उप्रत्ययः क्रियते। सः नित् अपि भवति, कित् अपि भवति। नित्वात् तत्र किं भवति, नित्याद्रि नित्यम् इत्यनेन आद्युदात्तता भवति। कस्य? इषु शब्दस्य। तर्हि अन्तोदात्तः एषः शब्दः सम्पन्नः भवति। नाम आद्युदात्तः एषः शब्दः सम्पन्नः भवति। आद्युदात्तश्चेत् तर्हि ततः परतः विद्यमानः स्वरः तु उदात्तः न तिष्ठति, सः तु भिन्नः भवति। आद्युदात्तः भवति, अन्तोदात्तः न भवति। अतः षु इत्यत्र विद्यमानः उकारः अन्तोदात्तः न भवति इति कारणतः तस्मात् परतः विद्यमानः मतुपः मकारः अपि उदात्तः न भवति। केन? ह्रस्वनुड्भ्यां मतुप इत्यत्र अन्तोदात्तात् इत्युक्तत्वात्। अतः इषु इत्यत्र यः इकारः सः न आदिः यः इकारः सः उदात्तः भवति इति कारणात् शेषनिघातः भवति। ततः अनुदात्तादिकं सर्वं कृत्वा षु इत्यत्र विद्यमानः उदात्तादनुदात्तस्य स्वरितेन स्वरितः सम्पद्यते। परन्तु अत्र मकारोत्तरवर्ती उकारः उदात्तः तु न भवति इति अस्ति विशेषः। कुतः? इषु इत्यत्र उ इति ह्रस्वः अस्ति चेदपि उदात्तः नास्ति, अन्तोदात्तता तस्य नास्ति। एतत् दलकृत्यप्रयोजनम्। स्पष्ट अवगतं महोदय। स्पष्टं खलु? ततः अत्र अन्यः अपि कश्चन विचारः अस्ति।
तत्र स्वरसम्बद्धा काचित् परिभाषा अस्ति। व्यञ्जनम् अविद्यमानवत् विद्यमानवत् इति। नाम स्वरविधौ मध्ये व्यञ्जनानि न परिगण्यन्ते, नाम व्यञ्जनानां व्यवधानम् अस्ति इति न परिगण्यते इति स्वराणां कृते उच्यते। नाम तत्र आ, इदानीं यथा उदाहरणाय अत्रैव पश्यामः सखायः अथवा कर्ण्वन्तः इति वा अक्षण्वन्तः अथवा अब्धिमान् इत्यत्र उदात्तादनुदात्तस्य स्वरितः इति कुर्मः खलु बहुत्र। यथा एतदेव अवलोकयामः। अत्र इषु इत्यत्र इकारः उदात्तः अस्ति सम्यक्। तदनन्तरम् उकारं वयम् अनुदात्तं कुर्मः। एवम् उक्त्वा उदात्तादनुदात्तः स्वरितः भवति। तर्हि उदात्तात् इत्यत्र पञ्चमी अस्ति। तर्हि पञ्चम्याः श्रवणेन तस्मात् इत्युत्तरस्य इत्यनेन परतः उकारः अव्यवहितः अपेक्षितः, परन्तु मध्ये तु षकारः अस्ति। अतः स्वरविधौ किम् उच्यते? व्यञ्जनम् अविद्यमानवत् भवति। नाम व्यञ्जनम् अस्ति चेदपि तद् अविद्यमानवत् भवति, विद्यमानं न भवति, तस्य व्यवधानं सह्यव्यवधानम् इत्युच्यते। तद् अत्र नास्ति। स्वरविधौ व्यञ्जनम् अविद्यमानवत् इ- इति एतत् अत्र न, अत्र न प्रकृते नास्ति, एतस्य सूत्रस्य विषये नास्ति। तेन महोदय, हा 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 एकः प्रश्नः अस्ति। तद् हा अत्र न प्रवर्तते इति कथम् अस्माभिः तद् निर्णेतुं शक्यते इति? तदर्थं इयं विधान परिभाषा अत्र न। हा तदर्थम् एषा परिभाषा सूत्रकारेण स्वव्यवहारेण एव ज्ञापिता अस्ति। यथा एतदेव स्वीक्रियताम् उदात्तादनुदात्तस्य स्वरितः इति। कदापि कस्माच्चित् उदात्तस्वरात् परतः अनुदात्तस्वरः लभ्येत वा? परिभाषाविषये प्रश्नः नास्ति हा, महोदय। हा। तत्र अत्र न प्रवर्तते इति तत्र सूत्रस्य तत्र व्यर्थता स्यात् इति भवति वा, अथवा किमपि अन्यत् अन्यत् कारणम् अस्ति वा इति हा, मम प्रकृते प्रश्नः। नुड् ग्रहणात् ज्ञापकात् एतत् सूत्रमस्ति खलु ह्रस्व नुड्भ्यां मतुप् इत्यत्र आमाम्। नुड् ग्रहणेन तथा ज्ञापयति। अस्तु। हा, अस्तु यतः महोदय। अत्र पृच्छतु, अत्र पश्यतु अक्षण्वतः इत्यत्र नुटः परतः अस्माभिः उदात्तविधानं कृतम्। एवं खलु? आम्। का वा अपेक्षा नुटः परतः इति वक्तुम्? नुटः प्राक्तनः यः स्वरः अस्ति क्ष इत्यत्र अकारः, सः ह्रस्वान्तः अस्ति एव खलु। ह्रस्वः अस्ति एव खलु। अतः तस्मात् परतः यः मतुपः अकारः अस्ति तस्य ग्रहणमेव साक्षात् क्रियताम्। आम् अवगतं महोदय, आम् अह। अवगतम् तर्हि अवगतम्। नुड् ग्रहणं व्यर्थं स्यात्। व्यर्थं सत् तत्र ज्ञापयति यत् स्वरविधौ व्यञ्जनम् अविद्यमानवत् इति एषा इति परिभाषा प्रकृते न न प्रवर्तते प्रवर्तते। अवगतम्। इत्यस्ति विषयः। तेन किं सिद्ध्यति इति चेत् हा, एषा परिभाषा अत्र न प्रवर्तते। ततः अग्रे किं मरुत्वानिन्द्रः इत्यस्ति खलु। न न मरुत्वानिन्द्रः नियुत्वान् वायवा इति। हम्म। हा अस्तु, तर्हि प्रकृते मरुत् इति शब्दः यः अस्ति तस्मात् शब्दात् मतुप् इति प्रत्ययः भवति। मरुत् इति शब्दः अपि कथं सिद्ध्यति? तत्र मृ धातोः मृग्रोवृतिः इत्यनेन सूत्रेण उति प्रत्ययः तस्य उत् अवशिष्यते। तर्हि मृ उत् धातोः गुणः भवति मर् उत् मरुत् इति जायते। ततः हम्म प्रकृते मरुत् इति शब्दः यः अस्ति सः प्रत्ययस्वरेण अन्तोदात्तः भवति आद्यदात्तश्च इति विधानेन। अतः अन्तोदात्तात् मरुत् इति शब्दात् परतः मतुप् इति प्रत्ययः यः अस्ति सः ह्रस्वात् परे नास्ति, ह्रस्वात् परः सः नास्ति। मध्ये तु अत्र तकारः अस्ति। अतः प्रकृतसूत्रमत्र न प्रवर्तते इति अस्ति विषयः।
न प्रवर्तते चेत् मतुपः यः मकारः अस्ति सः मकार नाम तकारव्यवधानकारणेन तकारव्यवधानकारणेन र उ इत्यत्र उकारात् परतः मतुपः मकारः मतुप् नास्ति यस्य वान् इति रूपेण श्रवणं जायमानम् अस्ति अतः कारणात् प्रकृते अ, ह्रस्वनुडिभ्यां मतुप् इत्यनेन मतुप् उदात्तः न भवति इत्यस्ति विषयः उदात्तः न भवति तकारव्यवधानकारणेन तकारस्य व्यवधानं च प्रकृते परिगण्यते स्वरविधौ व्यञ्जनम् अविद्यमानवत् इति परिभाषा अत्र न स्वीक्रियते इत्यत्र नूडग्रहणं ज्ञापकं भवति इति तु उक्तमेव अतः तत्र नाम उदात्तः न भवति तर्हि किं भवति प्रत्ययः परश्च आद्युदात्तश्च अपि च मतुप् यः अस्ति सः मतुप् पित् अस्ति खलु अनुदात्तौ सुप्पितौ इत्यनेन एषः व अनुदात्तः भवति मतुपः पित्करणस्य प्रयोजनमेव एतत् वर्तते अतः अनुदात्तौ सुप्पितौ इत्यनेन अनुदात्तः यदि जातः तर्हि उदात्तादनुदात्तस्य स्वरितः इत्यनेन तस्य स्वरितत्वविधानं क्रियते उदात्तादनुदात्तस्य स्वरितः इत्येतस्य कृते तु स्वरविधौ व्यञ्जनम् अविद्यमानवत् इति तु अत्र भविष्यत्येव परन्तु एतेन सूत्रेण यदा कार्यं करणीयं केन ह्रस्वनुडिभ्यां मतुप् तस्मिन् सन्दर्भे स्वरविधौ व्यञ्जनम् अविद्यमानवत् इति न प्रवृत्तं भविष्यति इत्यपि अत्र बुद्धिविवेकः करणीयः एतत् सूत्रविषये एव इदम् उच्यते नुड्ग्रहणात् ज्ञापकात् यत् स्वरविधौ व्यञ्जनम् अविद्यमानवत् इति न भवति अतः उदात्तादनुदात्तस्य स्वरितः इत्यनेन रु इत्यत्र विद्यमानात् उदात्तात् परतः वा इत्यत्र विद्यमानः स्वरः स्वरितः जायते इत्यस्ति विषयः अवगम्यते आं महोदय एषः एव अवगतम्। एषः एव विचारः न्यूत्वान् वायवा गहि इत्यत्रापि वर्तते अत्रापि न्यूतवान् इति स्थिते सर्वः अपि विचारः सः एव अस्ति यथा मरुत्वान् इत्यत्र कृतः अत्रापि मतुपः मकारः यः अस्ति सः उदात्तः न भवति इत्यस्ति विषयः सम्यक् एतद् आं वार् महोदय एतद् वार्तिकम् अस्ति किं रे शब्दाच्च नाम तत्र रे इति शब्दात् परतः यदा मतुप् भवति तदापि तस्य मतुपः यः मकारोत्तरप्रतीकारः अस्ति सः उदात्तः भवति रे शब्दात् मतुप् विहितः रेवान् इति जायते रेवान् इन्द्रे वतः इत्यस्ति समग्रम् तर्हि अत्र रेवान् इत्यत्र सूत्रे निमित्तानि यानि परिगणितानि तानि अत्र न सन्ति अतः वार्तिकं वक्तुम् आपतितम् अतः एतेन वार्तिकेन रे एतस्मात् परतः विद्यमानस्य मतुपः यः वान् इति रूपेण श्रूयमाणः अस्ति तस्य वकारः सः वकारः उदात्तः भवति ततः शेषनिघातः इति शेषनिघाते कृते रेवान् इति रूपं सिद्धं भवति इति भावः स्पष्टम् आं महोदय। इति अस्ति तर्हि अग्रे किं श्वः पठामः अस्तु महोदय। किं वंशीजी अस्तु महोदय नमस्कार महोदय, क्षम्यताम् अद्य चिन्ता मास्तु व्यस्तता अस्ति। चिन्ता मास्तु तर्हि इतः अग्रे श्वः द्रक्ष्यामः ओहो, अस्तु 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 महोदय, धन्यवादः। सम्यक् श्रौत्रारहन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवन्तोष्टूयमानोऽप्यगुणो बिभ्रुविजयते तरान् पूर्वार्धे कथितास्तु पञ्चमाध्यायवर्तिनः प्रत्यया अधः कथ्यन्ते तृतीयाध्यायगोचराः एवञ्च तत्र स्वरविषयकः एषः पाठः दशमः अस्माकं क्रमे प्रवृत्तः श्वः इतोपि अग्रे पठिष्यामः यथासम्भवं किञ्चित् साधयामः अस्तु नमः शुभरात्रि